रूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीम्। नामजात्यादिरूपेण स्थितां त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीम्। व्यक्ताव्यक्तस्वरूपेण हृदयं व्याप्य व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीम्। भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीम्। अन्तर्याम्यात्मना विश्वं आपूर्य हृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीम्। दैत्य विनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीम्। या दातुं संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीम्। सर्वभयप्रदां देवी सर्वसंशयनाशिनी श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीम्।
आयुष्याभिवृद्ध्यर्थं सह कुटुम्बस्य क्षेमस्थैर्यधैर्यवीर्यविजयभयायुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं पैडिबालगोत्रोद्भवस्य अनाद्यनन्तरूपां त्वां जननीं सर्वदेहिनां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीम्। जात्यादिरूपेण स्थितां त्वां परमेश्वरीं श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीम्। व्यक्तस्वरूपेण हृदयं व्याप्य व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीम्। भक्तानन्दप्रदां पूर्णां पूर्णकामकरीं परां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीम्। अन्तर्याम्यात्मना विश्वम् आपूर्य हृदि संस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीम्। सर्वदैत्य विनाशार्थं लक्ष्मीरूपां व्यवस्थितां श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीम्। या दातुं संस्थितां करवीरके श्रीविष्णुरूपिणीं वन्दे महालक्ष्मीं परमेश्वरीम्। सर्वाभयप्रदां देवीं सर्वसंशयनाशिनीं